भारती भावनस्तोत्रम् श्रितजनमुखसन्तोषस्य दात्रीं पवित्रां जगदवनजनित्रीं वेदवनेदान्तत्वां विभवनवरदां तां वृद्धितां वाक्यदेवीं सुमनस्य हदिगम्यां भारतीं भावयामि। विधिहरिहरवन्दां वेदनादस्वरूपां ग्रहरसरवशास्त्रज्ञापयित्रीं सुनेत्राम् अमृतमुखसमन्तां व्याप्तलोकां विधात्रीं सुमनस्य हदिगम्यां भारतीं भावयामि। कृतकनकविभूषां नृत्यगानप्रियां तां शतगुणहिमरश्मि रम्यमुख्याङ्गशोभां सकलदुरितनाशां विश्वभावां विभावां सुमनस्य हदिगम्यां भारतीं भावयामि। समरुचिफलदानां सिद्धिदात्रीं सुरेज्यां शमदमगुणयुक्तां शान्तिदां शान्तरूपाम् अगणितगुणरूपां ज्ञानविद्यां बुधाद्यां सुमनस्य हदिगम्यां भारतीं भावयामि। विकटविदितरूपां सत्यभूतां सुधांशां मणिमकुटविभूषां मुक्तिप्रदात्रीं मुनिनुतपदपद्मां स्विद्ददेश्यां विशालां सुमनस्य हदिगम्यां भारतीं भावयामि।